समाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। कियत्पर्यन्तम् अभवत्? वार्तिकाष्टकं द्रष्टव्यम्। आं सत्यम्। यथा भवन्तः अत्र एकम् आया चतुर्शानज विषये एक PPT तत्र कृतवान् आसम्। तद् वस्तुतः मया कृतं नास्ति, तत् सर्वं मम 1830 1830 अस्तु 1830 1830 इति सूत्रमासीत्। सम्प्रोतश्च कटच् इति सूत्रमासीत् खलु। सम्प्रोतश्च कटच् इति सूत्रमासीत्। एकनिमेषः कटच् इति सम्प्रोतश्च कटच् इति सूत्रम् उक्तं। सङ्कटं प्रकटम् उत्कटम् इति तत्र वार्तिकम् अलाभूतिलोमाभङ्गाभ्यो रचस्युपसंख्यानम् इति वार्तिकम्। तत्र केचन शब्दाः के शब्दाः भवन्ति। अलाभु, अनन्तरं के शब्दाः भवन्ति इति पश्यतु एकवारं। तत्र प्रथमवार्तिके तु अलाभु इति शब्दः अस्ति। अनन्तरं एकनिमेषः, तिल, उमा, भङ्ग, एते शब्दाः। अलाभु, तिल, उमा, भङ्ग इत्येभ्यः षष्ट्यन्तेभ्यः रजसि अभिधेये कटचः उपसंख्यानम् इति तत्र अस्ति। मनोरमायाम् अस्ति, मनोरमायां दत्तमस्ति। तत्र पश्यतु, अलाभु, अलाभु, तिल, उमा, समस्या। अलाभु, तिल, उमा, भङ्ग। तर्हि अलाभु शब्दात् रजः इत्यर्थे अलाभूनां रजः। अलाभु इति किमस्ति? लौकी। अलाभु इत्युक्ते लौकी। अलाभुवीणा इति अस्ति खलु। अलाभुवीणा निर्घोषः, अलाभुवीणा निर्घोषः इति पाणिनीयशिक्षायाम् अस्ति। अलाभु शब्दस्य प्रयोगः अस्ति। अलाभुवीणा इति लौकी वीणा, तद् भवति खलु एकतन्त्री, एकतारा इति भवति खलु। अलाभु तस्य यत् निष्कास्य शुष्कं तत् निष्कास्य तेन तत्र निर्माणं कुर्वन्ति, तद् अलाभुवीणा इति भवति। अलाभुवीणा तत्र वन् स्ट्रिङ्ग् एतद् भवति। एक एव तन्त्री भवति, एकतन्त्री, एकतारा, तत् उपयुज्य गीतानि गायन्ति, तथा भवन्ति। आम्, अलाभुवीणा इति भवति। भवन्तः जानन्ति, यदा मार्केट् मध्ये अपि आनयन्ति एवम् एकतन्त्री भवति, तत् उपयुज्य ते हिन्दी गीतानि सर्वं बहु सम्यक् वादयन्ति। तत् स्वीकृत्य वयं वादयितुं प्रयत्नं कुर्मः चेत् किमपि न भवति, तत् केवलं ते एव जानन्ति। अलाभुवीणा इति तादृशमस्ति। अस्तु। तर्हि पश्यतु, अलाबूनां रचः, अलाबूनां रचः इति अलाबुशब्दात् कटच्, कटच् मध्ये कट इति अवशिष्यते। तर्हि किं रूपं भवति? अलाबुकटम् इति भवति। अलाबुकटम्, अलाबुकटं भवति, तिलकटं भवति, उमाकटं भवति, भङ्काकटं भवति, एवं रूपाणि भवन्ति। तस्य रजः इत्यर्थः। एतेषां रजः नाम धूल्, रजः इति धूल् इति। द्वितीयं वार्तिकं, गोष्ठजादयः स्थानादिषु पशूनामभ्यः। गोष्ठजादयः स्थानादिषु पशुनामभ्यः इति। पशुनामभ्यः स्थानादिषु अर्थेषु गोष्ठजादयः प्रत्ययाः वक्तव्याः इत्यर्थः। पशुनामानि भवन्ति, तस्मात् तेषां स्थानम् इत्यर्थे गोष्ठच् इति प्रत्ययः भवति। यदा उदाहरणं, गोष्ठच् प्रत्ययः, गवां शाला, गोगोष्ठम् इति प्रयोगः। गोगोष्ठ, वस्तुतः गोष्ठम् इत्युक्ते गवां स्थानमस्ति, गवां स्थानं गोष्ठमस्ति, परन्तु कालान्तरे स गोष्ठम् इति शब्दः कालान्तरे सूत्रकारस्य काले गोः स्थानं गोष्ठमासीत्, सः नामरूपमासीत्, शब्दः आसीत्। वार्तिककारस्य कालखण्डपर्यन्तं गोष्ठ इति प्रत्ययः जातः, गोष्ठच् प्रत्ययः जातः। तेन कारणेन किं भवति? गोगोष्ठं, महिषगोष्ठम्, अजगोष्ठम् इत्यादि प्रयोगाः जाताः। वस्तुतः कारणं तत् गोष्ठच् इति प्रत्ययः जातः। कस्मिन् अर्थे? पशुनामभिः सह तेषां स्थानम् इत्यर्थे गोष्ठच् प्रत्ययः जातः। एतदेव भाषायाः डेवलप्मेण्ट् इति विकासः, एकया दृष्ट्या विकासः एषः। पश्यतु, मूलशब्दः गोष्ठम् इति कस्मिन् अर्थे अस्ति? गोष्ठं गवां स्थानं, गोस्थानं गोष्ठं। परन्तु कालान्तरे सर्वेषामपि प्राणिनां स्थानम् इत्यर्थे गोष्ठच् इति प्रत्ययः जातः। तेन तत्र कथं रूपं भवति? तत्र किं भवति रूपं भवति? पश्यतु, तत्र गोगोष्ठम् इति रूपं भवति। गोगोष्ठं, गोष्ठच् प्रत्ययः भवति। उदाहरणं गोगोष्ठं, गोशाला, गवां स्थानं, गोशब्दात् गोष्ठच् प्रत्ययः, चकारस्य लोपः, तर्हि गोगोष्ठम् इति रूपं भवति। महिषाणां स्थानं, महिषाणां शाला चेत् महिषगोष्ठं भवति, तर्हि महिषगोष्ठम् इति प्रयोगः भवति। तत्र एवं भवति अग्रे कालानुसारं। तदनन्तरम् अग्रे गच्छामः। तत्र किमस्ति? सङ्खाते कटच्, सङ्खाते कटच्। अप्रसृतावयवः सङ्घातः, प्रसृतावयवस्तु विस्तारः। सङ्घातः एकत्रितमस्ति। तत्र किमस्ति? षष्ठ्यन्तात् पशुवाचि पशुनामशब्देभ्यः समुदायार्थे कटच् प्रत्ययः भवति। यत्र संयुक्तः भवति, प्रसृतः न भवति, प्रसृतः न भवति, एकत्र भवति। समूहः द्विधा भवति। यदा एवं प्रसृतः अपि समूहः भवति, एकत्रितः समूहः अपि भवति। सर्वे मिलित्वा एकत्र तिष्ठन्ति इति अप्रसृतावयवः, अप्रसृतावयवः। प्रसृतावयवः तु विस्तृतः, सर्वत्र भवन्ति, किञ्चित् विस्तरेण भवन्ति, तर्हि तत्र विस्तारः इत्युच्यते। तस्य मिलित्वा भवति चेत् सङ्घातः इत्युच्यते। मूलतः समूहः एव। तर्हि पश्यतु, तत्र उदाहरणं किमस्ति? तस्य किमस्ति उदाहरणं? सङ्घातः, अवीनां सङ्घातः अविकटः, कटच् प्रत्ययः। अवीनां सङ्घातः अविकटः, एतत् सङ्घातार्थे अस्ति। अवि, अवि इत्युक्ते अजः, अजः न बकर, बकर यदा किं वदति भेड, भेड इति वदति खलु, अवि इति। अज इति सामान्य, एतद् भिन्नम्। एतद् यस्य यस्य शरीरात् तत्र तस्य तस्य केशाः भवन्ति, रोमाः भवन्ति, तान् रोमान् स्वीकुर्वन्ति ते वस्तुतः अवि, अवि इति अजः। तर्हि तत्र किं भवति? अवीनाम्, अवीनां किं गच्छति एतदेव, किमर्थं गच्छति? ओ अच्छा, मम पुस्तकं ल्याप्टाप् उपरि आगतं, तेन कारणेन स्वयम् अग्रे गतं। कम्प्यूटर् अपि बोर् अभवत्, भवान् बहु मन्दं मन्दं गच्छति इति दर्शयति इति मन्ये। शीघ्रं शीघ्रं गच्छतु इति सूचना स्यात्। सङ्घातः अविकटः। विस्तारे भिन्नं भवति। विस्तारे कथं भवति? विस्तारे पटच् इति प्रत्ययः भवति। विस्तारे पटच्, सङ्घाते कटच्, विस्तारे पटच्। तर्हि कथं भवति? अवीनां विस्तारः, अवीनां विस्तारः इत्यर्थे अविपटः इति रूपं भवति। अविपटः। द्वित्वे गोयुगच्, पश्यतु गोयुगच् इति प्रत्ययः। गोयुगच्, गोयुगम् इति वस्तुतः द्वयोः गोः समुदायः इति गोयुगं भवति, परन्तु पुनः प्रत्ययः जातः, सः प्रत्ययः जातः। तस्य अर्थः कः भवति? तत्र प्रकृत्यर्थगतद्वित्व इत्यर्थः। द्वौ वृषौ, वृषगोयुगमिति। तत्र द्वौ वृषौ, वृषभौ, तौ मिलित्वा द्वौ वृषौ इत्यर्थे वृषशब्दात् गोयुग प्रत्ययः भवति, गोयुगच्। द्वौ वृषौ इत्यर्थे वृषशब्दात् किं भवति? गोयुगच् प्रत्ययः भवति, गोयुगच्। द्वयोः कथनं यत्र भवति तत्र, तर्हि द्वयोः द्वित्ववाच्यौ, द्वित्वे वाच्ये पशुनामभिः, पशुनामभ्यः द्वित्वे वाच्ये, द्वित्वे वाच्ये गोयुगच् इति प्रत्ययः भवति। तत्र वृषगोयुगम् इति, दो बैल् इति वृषगोयुगम् इति शब्दः। षट्त्वे षड्गवच्, यत्र षट्त्वं दर्शनीयम्, एवमेव षड् इति षड् संज्ञा, षड् अभिधेया भवति पशुनामभ्यः, पशुवाची शब्देभ्यः। षण्णां गणः षड् इति करणीयं भवति, तत्र षड्गवच् इति प्रत्ययः भवति पशुनामभ्यः, षड्गवच्। यदा पश्यतु अश्व, षड् अश्वाः इत्यर्थे अश्वषड्गवम् इति प्रयोगः। षड् अश्वाः इत्यर्थे अश्वशब्दात् षड्गवच् इति प्रत्ययः, चकारस्य लोपः, अश्वषड्गवम् इति रूपं भवति, अश्वषड्गवम्। यदा स्नेहे तैलच्, यत्र स्नेहः भवति तादृशधान्यं, स्नेहः अस्माकं स्नेहः नास्ति, स्निग्धता इति तैलम् अन्तः भवति तादृशधान्यं। यदा तिलं, सर्षपः इत्यादि धान्यं भवति खलु, भवतां किं भवति तत्, भिन्न भिन्न। यस्मात् यस्मात् तैलं भवति तत्सर्वं। स्नेहे तैलच् प्रत्ययः। पश्यतु, तैलं तैलच् प्रत्ययः जातः वार्तिके। मूलशब्दः तैलम् इति तिलात् जातं तैलं। मूलशब्दः कथमस्ति? पाणिनेः काले मूलात् जातम् इति तैलम् इति शब्दः, अणु तैलम् इति शब्दः। वार्तिककारस्य कालपर्यन्तं तैलम् इति तैलच् इति प्रत्ययः जातः। तेन कारणेन तिलतैलं, सर्षपतैलम् इत्यादि प्रयोगाः भवन्ति। तिलतैलम् इति वदति, तिलतैलं, तिल का तेल। अरे तेल इत्युक्ते तिलः तिलादेव भवति, तत् तिल का तेल इति विशेषतया वक्तव्यं नास्ति। तैलम् इत्युक्ते तिलाद् भवति, तदेव तैलं। परन्तु अग्रे इदानीं भवन्तः मार्केट् गत्वा किं वदन्ति? तिल का तेल इति वदति। अरे तेल इत्युक्ते तिलात् जातं तेल, तत् तेल इत्युक्ते तिलादेव भवति, तस्य भेदः नास्ति। परन्तु वयं तथा न वदामः, तिल का तेल इति वदामः। किमर्थं? तेल इति तैलमिति कालान्तरे प्रत्ययः जातः। पश्यतु, स्नेहे तैलच्, तद् जनरलैसेशन् आफ् लाङ्ग्वेज् इति वदति, मीनिङ्ग् जनरलैसेशन् आफ् मीनिङ्ग् इति विस्तारीकरणं, भाषायाः अर्थस्य विस्तारीकरणं भवति। तर्हि तैलच् इति प्रत्ययः। स्निग्धधान्येभ्यः तैलम् इत्यर्थे तैलच् प्रत्ययः भवति। तत्र सर्षपतैलम्, इङ्गुदीतैलम्, इङ्गुदीतैलमपि अस्ति, इङ्गुदीतैलं तत्रापि एक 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 विशिष्टतैलम् अस्ति, तद् कस्यापि फलात् निष्कासयति इङ्गुदीतैलम्। अभिज्ञानशाकुन्तले कालिदासः तत्र किञ्चित् इङ्गुदीतैलं स्थापयति, हरिणशिशुः तस्य कुत्रचित् व्रणः जातः, तत्र शकुन्तला इङ्गुदीतैलं स्थापयति इति प्रयोगः अस्ति कालिदासः। अहं स्मरामि इङ्गुदीतैलम्। अस्तु, सर्षपतैलं, तदनन्तरं तिलतैलम् इत्यादि शब्दाः भवन्ति तत्र। एतद् वस्तुतः एवमस्ति भाषायाः विस्तारीकरणम्। भवने क्षेत्रे शाकटशाकिनौ इति वार्तिकम्। भवने क्षेत्रे शाकटशाकिनौ। तत्र एवमस्ति, किं किमस्ति तत्र? भवने क्षेत्रे अभिधेये, अर्थात् तत्र अस्ति यत्र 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 वपनं भवति तादृशक्षेत्रं, क्षेत्रे भवने क्षेत्रे अभिधेये, अर्थात् खेत् कृषिक्षेत्रं यत्र अभिधेयं भवति, तस्मात् मूलवाची शब्दात् शाकट इति शाकिन इति प्रत्ययद्वयं भवति। यदा उदाहरणम् इक्षुशाकटम्, इक्षवः इक्षूणां भवनं क्षेत्रम्, अर्थात् इक्षवः यत्र उत्पन्नाः भवन्ति, यत्र कृषिं कुर्वन्ति इक्षूणां, तद् इक्षुशाकटम् इति क्षेत्रम् इत्यर्थः। इक्षूणां क्षेत्रम् इक्षुशाकटम् अथवा इक्षुशाकिनम् इति प्रयोगः, इक्षुशाकिनम् इति प्रयोगः। एवं वार्तिकाष्टकं समाप्तम्। अवात् कुटारच्च, कुटारच्च इति अग्रिमं सूत्रम्। अवात् कुटारच्च, अवात् कुटार वा कुटीर वा, कुटीरच् वा, कुटीरच् अस्ति, कुटारः इति अत्र दृश्यते। उभयत्रापि मम कुटीर वा कुटार वा? कुटारजेव। परन्तु मम मुद्रिते पुस्तके कुटीर इति दृश्यते। PPT मध्ये PDF मध्ये कुटार इति दृश्यते, अवकुटीरः इति तत्र दृश्यते कुत्रचित्। अस्तु, कुटारः इत्येव पश्यामः। मनोरमायां कुटारः, मूलग्रन्थेऽपि कुटारः, व्याख्याने कुटीर। अस्तु नाम कुटार इति वयं गच्छामः। चात् कटच्, चकारग्रहणात्, सूत्रे चकारग्रहणात् कटच् प्रत्ययः अपि भवति इत्यर्थः। अव इति उपसर्गः। एतं वयं जानीमः। क्रियाविशिष्ट साधनवाचक अव इति उपसर्गात् स्वार्थे कुटीरच् अनन्तरं कटच् इति प्रत्ययद्वयं भवति इत्यर्थः। क्रियाविशिष्ट साधनवाचकाद् अवात् स्वार्थे कुटारच्च स्यादित्यर्थः। कटार कुटार इति द्वयं, विशेषार्थः नास्ति, स्वार्थे अस्ति। तत्र किमस्ति, कटच् इति अनुवर्तते। अवकुटारः इति शब्दः किञ्चित् झुका हुआ इस अर्थ में, एतस्मिन् अर्थे वस्तुतः अवकुटारः इति प्रयोगः। अवकटः इति, अवकटः वृक्षः। यदा वयं पश्यामः भो, एतत् सर्वम्, एते सर्वे शब्दाः बहु आवश्यकाः शब्दाः भवन्ति। यदा अस्माकं प्राङ्गणे एकः वृक्षः थोड़ा झुका हुआ वृक्षः, तर्हि वयं कथं सूचयामः? तस्य वृक्षस्य समीपम् आगच्छतु इति वक्तव्यं। झुका हुआ वृक्षस्य समीपम् आगच्छतु इति वदन्ति वा? तर्हि एतं शब्दं शृणोतु, पश्यतु, अवकुटस्य वृक्षस्य समीपम् आगच्छतु, अथवा अवकुटारस्य वृक्षस्य समीपम् आगच्छतु, अथवा तत्र वृक्षः अवकुटः अस्ति तत्र ध्यानं ददातु इति भवति। एते शब्दाः वस्तुतः पश्यतु, वयम् एतत् न जानीमः, वयम् एतं शब्दं वयं न जानीमः प्रयोगार्थं। यदा प्रयोगसन्दर्भे भवन्तः तत्र पुनः पुनः सर्कस् कुर्वन्ति, तत्र कर्तुं न शक्यते। यदा अहं तदेव आदितः तद्धितविषये वदामि, एतेषां शब्दानां नोटिङ्ग् कुर्वन्तु इति। कारणम् एतत् सर्वम् अस्माकं प्रयोगे अस्माभिः आनेतव्याः शब्दाः एते। एते सर्वे शब्दाः प्रयोगे आनेतव्याः, अन्यथा एते शब्दाः मृताः भवन्ति। एते शब्दाः मृताः भवन्ति अन्यथा। द्वित्रिवारं वक्तव्यं भवति। अवकुटः नाम किम्? आरे अवकुटः वृक्षः इत्युक्ते थोडा एवं नतः वृक्षः इत्यर्थः। नतः वृक्षः, अवनतः वृक्षः इति। कारणम् अवनत इति शब्दः तत्र स्यूटबल् नास्ति। किमर्थम्? अवनमनम् इत्यादिकं प्राणिप्रक्रिया, वृक्षस्य प्रक्रिया नास्ति। अवनमनं, नमनं, नतः इत्यादिकं प्राणिनां प्रक्रिया भवति। तत्तु केवलं प्राणिनामेव प्राणान् धरन्ति तेषां भवति, अन्येषां न भवति इति अस्ति। रैट्। नते नासिकायाः संज्ञायां टीटं नाटं ब्रढचः इति प्रत्ययत्रयं। नते नासिकायाः संज्ञायां के प्रत्ययाः? टीटच्, नाटच्, भ्रटच् इति प्रत्ययत्रयं तत्र। प्रत्ययत्रयं भवति, विशिष्टप्रत्ययाः। के प्रत्ययाः? टीटच्, नाटच्, भ्रटच्। यस्य नासिका किञ्चित् नतः अस्ति, किञ्चित् नतः नासिका अस्ति, तस्य कृते प्रयोगः एषः। कथं प्रयोगः भवति? सः भवति नासिकाया नतम् इति सः अवटीटः। अवटीटः इति शब्दः। अवटीटः पुरुषः, अवटीटा स्त्री। तर्हि तस्याः मङ्गोलियन् नासिका अस्ति, तर्हि किं भवति? चैनीस् नासिका भवति चेत् अवटीटा नासिका इति प्रयोगः भवति। तत्र नते नासिकायाः संज्ञायां टीट, नाट, भ्रट, तर्हि त्रयं रूपत्रयं। किं किम् अस्ति? अवादित्येव अर्थः, अवादित्येव नतं नमनं, नासिकायाः नतम् अवटीटम्, अवनाटम्, अवभ्रटम् इति शब्दत्रयम्। इति शब्दत्रयम्। अव इत्यस्मात् शब्दात् टीटच् प्रत्ययः भवति चेत् अवटीटम्, नाटच् प्रत्ययः भवति चेत् अवनाटं, भ्रटच् प्रत्ययः भवति चेत् अवभ्रटम्। अवभ्रटम् इति भवति। अग्रे गच्छामः। अग्रिमं किमस्ति? तद्योगा नासिका अवटीटा इति। पुरुषः अपि अवटीटः, नासिका चेत् अवटीटा नासिका, तद्युक्तः पुरुषः अवटीटः पुरुषः। यस्य न केवलं नासिका इति विवक्षा भवति चेत् कथं भवति? अवटीटा अवटीटा इति, अवटीटा नासिका। परन्तु पुरुषः अपि अवटीटः इति प्रयोगः। अग्रे नेर्बिडच् बरीसचौ इति अग्रिमं सूत्रम्। नेः बिडच् बिरीसचौ प्रत्ययौ। नेः बिडच् बिरीसचौ नासिकायाः संज्ञायाम् इति अनुवर्तते पूर्वसूत्रात्। नेः नासिकायाः नते अर्थे बिडच् बिरीसच् द्वौ प्रत्ययौ स्तः। निबिडच् नेः नासिकायाः नते अर्थे बिडच् बिरीसच् द्वौ प्रत्ययौ। तत्र निबिडं निबीरिसम् इति शब्दद्वयं। निबिडं, निबिडम् इत्युक्ते उभयमपि अस्ति। यदा यस्य यस्य नासिका अवनता अस्ति, अवनता नासिका इत्यर्थे निबिडा इति प्रयोगः। नतनासिकायुक्तः पुरुषः अपि निबिडः, सः निबिडः अस्ति इत्युक्ते कः अर्थः? सः नासिकया नतः अस्ति इति अर्थः। तस्य नासिका नतनासिका अस्ति इति निबिडः। निबिडः इति शब्दः। अपरः तु किमस्ति? अपरः शब्दः कः? निबिरिसम् इत्यपि शब्दः। एवमेव अन्यशब्दाः अपि अत्र तदैव समानार्थे इतोपि अस्ति। अग्रिमं सूत्रम् इनच् पिटच् चिकचिच। इनच् पिटच् चिकचिच इति अग्रिमं सूत्रं किमस्ति? इनच् पिटच् चिकचिच इति सूत्रं। सूत्रोच्चारणमेव किञ्चित् विचित्रमस्ति। इनच् पिटच् चिक चि च, चिक चि च, च इति चकारग्रहणं। चिकचि इत्युक्ते चिक अनन्तरं चि इत्यनयोः समाहारद्वन्द्वात् चिकचि इति प्रयोगः। तत्र एवमस्ति, तत्र नते नते नासिका नते नतं नयनं नते नते नासिकायाः संज्ञायाम् इत्यर्थे तत्र किं भवति? इनच् तथा पिटच् इति प्रत्ययः भवति। प्रकृति तस्य किं भवति? यदि इनच् प्रत्ययः भवति चेत् चिक इति आदेशः भवति, पिटच् प्रत्ययः भवति चेत् चि इति आदेशः भवति। नि उपसर्गः, नि उपसर्गात् इनच् प्रत्ययः भवति चेत् तत्र नि इत्यस्य स्थाने चिक् भवति। नि इत्यस्मात् पिटच् इति प्रत्ययः भवति चेत् नि इत्यस्य स्थाने चि आदेशः भवति। तर्हि चिक अनन्तरं चि इति आदेशद्वयम्, इनच् पिटच् इति प्रत्ययद्वयम्। कस्मात् भवति? नि इति उपसर्गात् भवति। नि इति उपसर्ग। सो नि प्लस् इनच्, नि प्लस् इनच् किं भवति? नि इनच् भवति। नि इत्यस्य स्थाने चिक भवति, चिक। तर्हि किं भवति? शिखा भवति चेत् शिखा इना, चिकिना इति भवति। चिकिनम् इति शब्दः भवति, चिकिनम्। तदर्थमेव वार्तिकं तत्र तत्र सूत्रार्थं पश्यतु। नासिकायाः नते अभिधेये इनच् पिटचौ प्रत्ययौ प्रकृतेः चिक चि इत्यादेशौ च। सूत्रार्थः स्पष्टः। नासिकायाः नते अर्थे अभिधेये इनच् पिटचौ प्रत्ययौ, नेः इति अनुवर्तते तत्र, इनच् पिटचौ प्रत्ययौ प्रकृतेः नेः, प्रकृति नि नेः किं भवति? चिक चि इति आदेशौ च, चिक चि इति आदेशौ च। चिक इत्यत्र अकारः उच्चारणार्थः, तेन कारणेन चिक इत्येव भवति। चिक अकारः उच्चारणार्थः, तर्हि चिक इन चिकिन सुप्रत्ययमादेशे पूर्वरूपे चिकिनम् इति रूपं भवति, चिकिनम्। अनन्तरम् अपरं रूपं किं भवति? चिपिटम् इति भवति। पिटच् प्रत्ययः भवति, नि पिटच्, नि पिटच्, नि इत्यस्य स्थाने चि भवति, तर्हि चिपिटम्, चिपटम् इति भवति। तत्र अपरमेकं नियमः अस्ति, कप्रत्ययचिकादेशौ च वक्तव्यौ इति एकं वार्तिकमपि अस्ति। कप्रत्ययचिकादेशौ च वक्तव्यौ, तस्य कः अर्थः? उक्तनेः पूर्वोक्तप्रकारेण पूर्वोक्तनेः इत्यस्मात् कप्रत्ययः भवति, प्रकृतेः चिकादेशः अपि भवति। नेः किं भवति? कप्रत्ययः, नि क। प्रकृतेः स्थाने किं भवति? चिक आदेशः, तर्हि नि इत्यस्य स्थाने चिक, चिक कि, अकारस्य उच्चारणार्थः अकारः, तर्हि चिक कि, चिक्की इति रूपं भवति, चिक्की। चिक् चिक्की न चिक्कम्, चिक्कम् इति भवति अमादेशं पूर्वरूपं। किं भवति? चिक आदेशः कप्रत्ययः, चिक्क इति भवति। चिक्कः इत्युक्ते नतनासिकः इत्यर्थः। चिक्कः इति कस्यचित् नाम स्थापयितुं शक्यते, चिक्कः सः, सः चिक्कः, सा चिक्का। अस्तु, खिन्नस्य चिलपिललश्चास्य चक्षुषी इति वार्तिकम्। किं वार्तिकमस्ति? इतोपि एकवार्तिकम् अस्ति, क्लिन्नः। यदा क्लिन्नः भवति गिल, क्लिन्नः भवति क्लिन्न, क्लिन्न क्लिन्नस्य चिल पिल लश्च अस्य चक्षुषी, चक्षुषी इति तत्र एकं वार्तिकम्। नि उपसर्गात् कप्रत्ययः, नि इत्यस्य स्थाने चिल आदेशः भवति, चिल। कस्मिन् अर्थे? नेत्रार्थे। यस्य यस्य नेत्रं सर्वदा क्लिन्नं भवति इत्यर्थः। यस्य नेत्रं सर्वदा क्लिन्नं भवति इत्यर्थे कः शब्दः भवति? क्लिन्ने चक्षुषि अस्य इत्यर्थे चिल्लः इति प्रयोगः। चिल्लः, चिल्लः इति प्रयोगः। चिल्लः इत्युक्ते तस्य नेत्रे सर्वदा रोदनं कृतवान् इव दृश्यते, सर्वदा नेत्रे जलं दृश्यते, तर्हि तादृशः चिल्लः। ए भवान् किमर्थं चिल्लः इव दृश्यते इत्युक्ते भवतां मुखे किमर्थम् एवं नेत्रे एवं दृश्यते इत्यर्थः चिल्लः इति। चिल्ले चक्षुषि अस्य इत्यर्थे चिल्लः इति शब्दः। तत्र नि इति शब्दात् किं भवति? कः प्रत्ययः भवति? नि इति शब्दात् कः प्रत्ययः भवति? नीका, तस्य पुनः चिक, किं किं भवति अत्र क्लिन्ने चक्षुषि इत्यर्थे तत्र चिल्लः पिल्लः, चिल्लः पिल्लः इति रूपद्वयं भवति। क्लिन्ने चक्षुषि, अन्यत् किमस्ति चिल पिल इति समाहारद्वन्द्वं, क्लिन्ने अस्य चक्षुषि इति विग्रहे क्लिन्न शब्दाद् अस्य चक्षुषि इत्यर्थे लप् प्रत्ययः भवति। क्लिन्न शब्दाद् शब्दः क्लिन्न शब्दः, तस्माद् लप् प्रत्ययः, प्रकृतेः चिल आदेशः। तर्हि क्लिन्न इत्यस्य स्थाने चिल भवति, प्रत्ययः ल भवति, चिल ल चिल्ल। एवमेवम् अपरमपि एवं भवति। पिल एतौ एव आदेशौ स्तः। पिल तत्र क्लिन्नशब्दस्य पिल भवति चेत् पिल्ल। चूल च, चूल इत्यपि भवितुमर्हति। चुल्लः इति प्रयोगः अस्ति। चुल्लः क्लिन्नशब्दस्य चुल इति प्रत्ययः आदेशः भवति। चुल ल चुल्ल चुल्लः। क्लिन्न ल इति भवति, क्लिन्न ल इति भवति। क्लिन्न इत्यस्य स्थाने चुल इति आदेशः भवति, तर्हि चुल्लः इति प्रयोगः। समानार्थः आर्द्रे अक्षिणि अक्षिणि। तावद् वयम् अत्र तिष्ठामः इदानीम्। अहं बहु श्रान्तः जातः।